नमस्ते प्रिय प्रेक्षकाः। अत्र ज्योतिषशास्त्रे योगविषयः एव अस्माकं चर्चायाम् आगच्छति। अत्र योगविषये वयं चतुर्ग्रहचर्चाविषयमेव कुर्मः। अत्र चतुर्ग्रहयोगे आगच्छन्तः ग्रहाः द्वौ पापग्रहौ द्वौ शुभग्रहौ च भवति। अत्र शुभग्रहौ गुरु शुक्रौ स्तः, पापग्रहौ आदित्यः अस्य पुत्रः शनिश्च भवतः। अस्य योगप्रतिपादित श्लोकः भवन्तः शृण्वन्तु। लुब्धः कविप्रधानः कारुगनाथोऽधिपश्च नीजानाम् आदित्यार्किशिदार्यै जातः राज्ञां भवेदिष्टः। अनन्तरं योगस्य सारांशः अहं वदामि, भवन्तः शृण्वन्तु। योगेयं जातः जनः लुब्धः भवति। यद्यपि अयं जनः धनेन पूर्णः भवति, तथापि धनविनियोगे धनस्य व्ययकरणे सः लुब्धः भवति इत्यर्थः। पुनः सः कविः भवति। सः अस्य रचनाशीलमस्ति, कवयति इति कविः। पुनः सः प्रधानश्च भवति, समाजे अस्य प्राधान्यमस्ति। सः कारुगनाथः भवति। सः शिल्पकर्मणि सः अतिकुशलः भवति। कारुगानां नाथः भवति, कारुगनाथः इत्यर्थः। पुनः सः नीचानाम् अधिपः भवति। सः समाजे अधस्थितानां जनानां पुरतः स्थित्वा सः नीचानाम् अधिपः भवति। अस्मादाधिपत्यात् अस्य समाजे नीचानां स्नेहवात्सल्यानि लभन्ते। अद्य समाजे राष्ट्रीयतले च ईदृशानां जनानां समर्थनं सम्यक् रीत्या लभन्ते। अतः राष्ट्रीयप्रक्रियासु अस्य प्राधान्यं लभते च। पुनः सः जनः राज्ञाम् इष्टः भवेत्। सः राजवल्लभः भवति। राजा तम् अङ्गीकरोति। अतः अस्य कवित्वगुणं, प्राधान्यविषयं, नीचानां जनानां समर्थनं च, अधिकारिणः प्रियत्वम् अस्य जनस्य लभते इति श्लोकस्य अस्य सारांशः। धन्यवादः।